ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे। अथ अष्टमाध्यायस्य प्रथमः पादः। सर्वस्य द्वे तस्य परमां रेडितम् तस्य परमां रेडितम् तस्य परमां रेडितम् अनुदात्तं च नित्यवीप्सयोः परेर्वर्जनीम् प्रसमुपोदः पादपूरणे उपर्यध्यदसस्सामीप्ये वाक्यादेरामन्त्रितस्यासूयासम्मतिकोपकुत्सनभर्त्सनेषु एकं बहुव्रीहिवत् आबाधे च कर्मधारयवदुत्तरेषु प्रकारे गुणवचनस्य अकृच्छ्रे प्रियसुखयोरन्यतरस्याम् अकृच्छ्रे प्रियसुखयोरन्यतरस्याम् यथा स्वे यथायथम् द्वन्द्वं रहस्यमर्यादावचनव्युत्क्रमणयज्ञपात्रप्रयोगाभिव्यक्तिषु पदात् अनुदात्तं सर्वमपादादौ आमन्त्रितस्य च युष्मदस्मदो षष्ठी चतुर्थी द्वितीयास्थयोर्वान्नावौ युष्मदस्मदोषष्ठी चतुर्थी द्वितीयास्थयोर्वान्नावौ
युष्मदस्मदो षष्ठी चतुर्थी द्वितीयास्थयोर्वानावौ बहुवचनस्य वस्नसौ बहुवचनस्य वस्नसौ बहुवचनस्य वस्नसौ ते मयावेकवचनस्य ते मयावेकवचनस्य ते मयावेकवचनस्य त्वामौ द्वितीयायाः त्वामौ द्वितीयायाः त्वामौ द्वितीयायाः न च वाहाहैव युक्ते न च वाहाहैव युक्ते न च वाहाहैव युक्ते पश्यार्थैश्चानालोचने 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 स पूर्वायाः प्रथमाया विभाषाम् स पूर्वायाः प्रथमाया विभाषाम् स पूर्वायाः प्रथमाया विभाषाम् तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः तिङ्गतिङ्गः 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 नलुट् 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 निपातैर्यद्यदिहन्तकुविन्नेच्छेच्छण्कच्चिद्यत्र युक्तम् निपातैर्यद्यदिहन्तकुविन्नेच्छेच्छण्कच्चिद्यत्र युक्तम् निपातैर्यद्यदिहन्तकुविन्नेच्छेच्छण्कच्चिद्यत्र युक्तम् नः प्रत्यारम्भे नः प्रत्यारम्भे नः प्रत्यारम्भे सत्यं प्रश्ने सत्यं प्रश्ने सत्यं प्रश्ने अङ्गाप्रातिलोम्ये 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 हि च हि च हि च छन्दस्यनेकमपि साकाङ्क्षम् छन्दस्यनेकमपि साकाङ्क्षम् छन्दस्यनेकमपि साकाङ्क्षम् यावद्यथाभ्याम् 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 पूजायां नानन्तरम् पूजायां नानन्तरम् पूजायां नानन्तरम् उपसर्गव्यपेतं च उपसर्गव्यपेतं च उपसर्गव्यपेतं च तु पश्य पश्यताहैः पूजायां तु पश्य पश्यताहैः पूजायां तु पश्य पश्यताहैः पूजायां अहो च अहो च अहो च शेषे विभाषाम् शेषे विभाषाम् शेषे विभाषाम् पुरा च परीप्सायाम् पुरा च परीप्सायाम् पुरा च परीप्सायाम्
नन्वित्यनुज्ञैषणायाम् नन्वित्यनुज्ञैषणायाम् किं क्रियाप्रश्नेनुपसर्गमप्रतिषिद्धम् किं क्रियाप्रश्नेनुपसर्गमप्रतिषिद्धम् किं क्रियाप्रश्नेनुपसर्गमप्रतिषिद्धम् लोपे विभाषाम् लोपे विभाषाम् लोपे विभाषाम् ये हि मन्ये प्रहासे लृट् ये हि मन्ये प्रहासे लृट् ये हि मन्ये प्रहासे लृट् जात्वपूर्वम् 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 किं वृत्तं च चिदुत्तरम् किं वृत्तं च चिदुत्तरम् किं वृत्तं च चिदुत्तरम् आहो उताहो चानन्तरम् आहो उताहो चानन्तरम् आहो उताहो चानन्तरम् शेषे विभाषाम् शेषे विभाषाम् शेषे विभाषाम् गत्यर्थलोटालृण्णचेत्कारकम् सर्वान्यत् गत्यर्थलोटालृण्णचेत्कारकम् सर्वान्यत् गत्यर्थलोटालृण्णचेत्कारकम् सर्वान्यत् लोच्छम् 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 विभाषितं सोपसर्गमनुत्तमम् विभाषितं सोपसर्गमनुत्तमम् विभाषितं सोपसर्गमनुत्तमम् हन्त च हन्त च हन्त च आमयेकान्तरमामन्त्रितमनन्तिके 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 यद्धितु परं छन्दसीं यद्धितु परं छन्दसीं यद्धितु परं छन्दसीं चनचिदिव गोत्रादितद्धिताम्रेडितेष्वगतेः चनचिदिव गोत्रादितद्धिताम्रेडितेष्वगतेः चनचिदिव गोत्रादितद्धिताम्रेडितेष्वगतेः चादिषु च चादिषु च चादिषु च च वायोगे प्रथमाम् च वायोगे प्रथमाम् च वायोगे प्रथमाम् हेति क्षियायाम् हेति क्षियायाम् हेति क्षियायाम् अहेति विनियोगे च अहेति विनियोगे च अहेति विनियोगे च चाहलोपये वेत्यवधारणम् चाहलोपये वेत्यवधारणम् चाहलोपये वेत्यवधारणम् चादिलोपे विभाषाम् चादिलोपे विभाषाम् चादिलोपे विभाषाम् वैवावेति च छन्दसीम् वैवावेति च छन्दसीम्
वैवावेति च छन्दसीम् एकान्याभ्यां समर्थाभ्यां एकान्याभ्यां समर्थाभ्यां एकान्याभ्यां समर्थाभ्यां यद्वृत्तान्नित्यं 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 पूजनात् पूजितमनुदात्तं काष्ठादिभ्यः पूजनात् पूजितमनुदात्तं काष्ठादिभ्यः पूजनात् पूजितमनुदात्तं काष्ठादिभ्यः सगतिरपितिं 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 कुत्सने च सुप्यगोत्रादौ कुत्सने च सुप्यगोत्रादौ कुत्सने च सुप्यगोत्रादौ गतिर्गतौ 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 तिङि चोदात्तवती तिङि चोदात्तवती तिङि चोदात्तवती आमन्त्रितं पूर्वमविद्यमानवत् आमन्त्रितं पूर्वमविद्यमानवत् आमन्त्रितं पूर्वमविद्यमानवत् नामन्त्रिते समानाधिकरणे सामान्यवचनम् नामन्त्रिते समानाधिकरणे सामान्यवचनम् नामन्त्रिते समानाधिकरणे सामान्यवचनम् विभाषितं विशेषवचने बहुवचनम् विभाषितं विशेषवचने बहुवचनम् विभाषितं विशेषवचने बहुवचनम् इति अष्टाध्यायी सूत्रपाठे अष्टमाध्यायस्य प्रथमः पादः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे